श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री शंकराचार्य विरचितं मातृपञ्चकम्। आस्तां तावदियं प्रसूति समये दुर्वारशूलव्यता नैरुच्यं तनुशोषणं मलमयी शय्या च सांवत्सरी एकस्यापि न गर्भभारभरनक्लेशस्य यस्य क्षमो धातुं निष्कृतिमुन्नतोऽपि तनयः तस्यै जनन्यै नमः। आस्तां तावदियं प्रसूति समये दुर्वारशूलव्यता नैरुच्यं तनुशोषणं मलमयी शय्या च सांवत्सरी एकस्यापि न गर्भभारभरनक्लेशस्य यस्य क्षमो धातुं निष्कृतिमुन्नतोऽपि तनयः तस्यै जनन्यै नमः। गुरुकुलमुपसृत्य स्वप्नकाले तु दृष्ट्वा यति समुचितवेषं प्रारुधो मां त्वमुच्चैः गुरुकुलमत सर्वं प्रारुधत्ते समक्षं सपदि चरणयोस्ते मातरस्तु प्रणामः। न दत्तं मातस्ते मरणसमये तोयमपि वा स्वदा वा नो दत्ता मरणदिवसे श्राद्धविधिना न जप्तो मातस्ते मरणसमये तारकमनुः अकाले सम्प्राप्ते मयि कुरु दयां मातरतुलाम्। मुक्तामनिस्त्वं नयनं ममेति राजेति जीवेति चिरं सुतत्वम् इत्युक्तवत्यास्तव वाचि मातः ददाम्यहं तण्डुलमेष शुष्कम् अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः कृष्णेति गोविन्द हरे मुकुन्देति अहो जनन्यै रचितोऽयमञ्जलिः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः कृष्णेति गोविन्द हरे मुकुन्देति अहो जनन्यै रचितोऽयमञ्जलिः इति मातृपञ्चकं समाप्तम्।